अथ 84तमः सर्गः। राममाश्वासमाने तु लक्ष्मणे भ्रातृवत्सले निक्षिप्य गुल्मान् स्वस्थाने तत्रागच्छद्विभीषणः। नानाप्रहरणैर्वीरैश्चतुर्भिरभिसंवृतः नीलाञ्जनचयाकारैर्मातङ्गैरिव यूथपैः सोऽभिगम्य महात्मानम् राघवम् शोकलालसम्। वानरांश्चापि ददृशे बाष्पपर्याकुले क्षणान् राघवम् च महात्मानमिक्ष्वाकुकुलनन्दनम् ददर्श मोहमापन्नम् लक्ष्मणस्याङ्कमाश्रितम्। व्रीडितम् शोकसन्तप्तम् दृष्ट्वा रामम् विभीषणः अन्तर्दुःखेन दीनात्मा किमेतदिति सोऽब्रवीत्। विभीषणमुखम् दृष्ट्वा सुग्रीवम् तांश्च वानरान् लक्ष्मणोवाच मन्दार्थमिदम् बाष्पपरिप्लुतः। हता इन्द्रजिता सीता इति श्रुत्वैव राघवः हनूमद्वचनात् सौम्य ततो मोहमुपाश्रितः। कथयन्तम् तु सौमित्रिम् सन्निवार्य विभीषणः पुष्कलार्थमिदम् वाक्यम् विसञ्ज्ञम् राममब्रवीत्। मनुजेन्द्रार्तरूपेण यदुक्तस्त्वम् हनूमता तदयुक्तमहम् मन्ये सागरस्येव शोषणम्। अभिप्रायम् तु जानामि रावणस्य दुरात्मनः सीताम् प्रति महाबाहो न च घातम् करिष्यति। याच्यमानः सुबहुशो मया हितचिकीर्षुणा वैदेहीमुत्सृजस्वेति न च तत्कृतवान् वचः। नैव साम्ना न दानेन न भेदेन कुतो युधा सा द्रष्टुमपि शक्येत नैव चान्येन केनचित्। वानरान्मोहयित्वा तु प्रतियातः स राक्षसः मायामयीम् महाबाहो ताम् विद्धि जनकात्मजाम्। चैत्यम् निकुम्भिलामद्य प्राप्य होमम् करिष्यति हुतवानुपयातो हि देवैरपि सवासवैः। दुराधर्षो भवत्येष सङ्ग्रामे रावणात्मजः तेन मोहयता नूनमेषा माया प्रयोजिता। विघ्नमन्विच्छता तत्र वानराणाम् पराक्रमे ससैन्यास्तत्र गच्छामो यावत्तन्न समाप्यते। त्यजैनम् नरशार्दूलमिथ्या सन्तापमागतम् सीदते हि बलम् सर्वम् दृष्ट्वा त्वाम् शोककर्षितम्। इह त्वम् स्वस्थहृदयस्तिष्ठ सत्त्वसमुच्छ्रितः लक्ष्मणम् प्रेषयास्माभिः सह सैन्यानुकर्षिभिः। एष तम् नरशार्दूलो रावणिम् निशितैः शरैः त्याजयिष्यति तत्कर्म ततो वध्यो भविष्यति। तस्यैते निशितास्तीक्ष्णाः पत्रिपत्राङ्गवाजिनः पतत्रिण इवा सौम्याः शराः पास्यन्ति शोणितम्। तत्सन्दिश महाबाहो लक्ष्मणम् शुभलक्षणम् राक्षसस्य विनाशाय वज्रम् वज्रधरो यथा मनुजवरणकालविप्रकर्षो रिपुनिधनम् प्रति यत्क्षमोऽद्य कर्तुम्। त्वमतिसृज रिपोर्वधाय वज्रम् दिविजरिपोर्मथने यथा महेन्द्रः। समाप्तकर्मा हि स राक्षसर्षभो भवत्यदृश्यः समरे सुरासुरैः। युयुत्सता तेन समाप्तकर्मणा भवेत्सुराणामपि संशयो महान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 84तमः सर्गः।